दशकं 21 मध्योद्भवे भुव इलावृतनाम्नि वर्षे गौरी प्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानम् सङ्कर्षणात्मकमधीश्वर संश्रये त्वाम् भद्राश्वनामक इलावृतपूर्ववर्षे भद्रश्रवोभिऋषिभिः परिणूयमानम् कल्पान्तगूढनिगमोद्धरणप्रवीणम् ध्यायामि देवहयशीर्षतनुं भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदम् नरहरिं भगवन् भवन्तम् वर्षे प्रतीचि ललितात्मनि केतुमाले लीलाविशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणम् तस्याः प्रियाय धृतकामतनुं भजे त्वाम् रम्येऽप्युदीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमाणम् भक्तैकवत्सलममत्सरहृत्सुभान्तम् मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षं हिरण्मयसमाह्वयमौत्तराहम् आसीनमद्रिधृतिकर्मठकामठाङ्गम् संसेवते पितृगणप्रवरोर्यमायम् तं त्वां भजामि भगवन् परचिन्मयात्मन् किं चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्ट्राङ्ग्रघृष्टघनपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विघ्ननुतयज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसखः परिपाहि भूमन् प्लार्क्षेकरूपमयि शाल्मल इन्दुरूपम् द्वीपे भजन्ति कुशनामनिवह्निरूपम् क्रौञ्चेऽम्बुरूपमथ वायुमयं च शाके त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासु रुन्धिनरकं मम सिन्धुषायिन् पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षम् नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ दशकं 22
अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमी गुरोर्गिराकाननमेत्य सुधृष्टशीलां कुलटां मदाकुलाम् स्वतः प्रशान्तोऽपि तदाहृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः दधौ भवन्नामयुते सुते रतिम् समृत्युकाले यमराजकिङ्करान् भयङ्करांस्त्रीनभिलक्षयन् भिया पुरामनाक्त्वत्स्मृतिवासनाबलाद् जुहाव नारायणनामकं सुतम् दुराशयस्यापि तदात्वनिर्गतत्वदीय नामाक्षरमात्रवैभवात् पुरोऽभिपेतुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटा मनोहराः अमुं च सम्पाश्य विकर्षतो भटान् विमुञ्चतेत्यारुरुधुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापं निखिलं न्यवेदयन् भवन्तु पापानि कथं तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तते द्वयीम् इति प्रभो त्वत्पुरुषा बभाषिरे अनेन भोजन्मसहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीन्नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे नृणामबुद्ध्यापि मुकुन्दकीर्तनम् दहत्यघौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे इतीरितैर्याम्यभटैरपाश्रिते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदनशङ्कितो यमः त्वदङ्घ्रिभक्तेषु च गम्यतामिति स्वकीयभृत्यानशिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम्। दशकं 23 प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनं व्यधितसर्गविवृद्धिकामः आविर्बभूविथ तदा लसदष्टबाहुः तस्मै वरं दधिततां च वधूमसिक्नीम् तस्यात्मजास्त्वयुतमीश पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापम् भक्तोत्तमस्तृषिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिः सृजतः कुलौघान्
दौहित्रसूनुरथ तस्य स विश्वरूपः तुवत्स्तोत्रवर्मितमजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्घैरमुह्यदवशस्तव माययासौ तं नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् कस्यामि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चनविधौ नृपतिं ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोत्थ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमिति रन्वभजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन्नचिरतोऽनुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरूप्य गिरिमाप्यमहत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिम् तं शङ्करं परिहसन्नु मयाभिषेपे निःसम्भ्रमस्त्वयमयाचितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रम् शत्रोरपि भ्रममपास्य गतः पदं ते त्वत्सेवनेनदितिरिन्द्रवधोद्यतापि तान् प्रत्युतेन्द्रसुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमवमां पवनालयेश। दशकं 24 हिरण्याक्षे पौत्रिप्रवरवपुषा देव भवता हते शोकक्रोधग्लपित धृतिरेतस्य सहजः हिरण्यप्रारम्भः कशिपुरमराराति सदसि प्रतिज्ञामातेने तव किल वधार्थं मधुरिपो विधातारं घोरं स खलु तपसित्वा न चिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनम् वरं लब्ध्वा दृप्तो जगदिह भवन्नायकमिदं परिक्षुन्दन्निद्राद् अहरतदिवं त्वाम् अगणयन् निहन्तुं त्वां भूयः तव पदमवाप्तस्य च रिपोः बहिर्दृष्टेरन्तर्दधितहृदये सूक्ष्मवपुषा न दन्नुच्चैस्तत्राप्यखिल भुवनान्ते च मृगयन् भिया यातं मत्वा स खलु जितकाशी निववृते ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापाणेः अधिगतभवद्भक्तिमहिमा स वै जात्या दैत्यः शिशुरपि
समेत्यत्वैरतिम् गतस्त्वद्भक्तानाम् वरद परमोदाहरणताम् सुरारीणाम् हास्यम् तव चरणदास्यम् निजसुते स दृष्ट्वा दुष्टात्मा गुरुभिरशिशिक्षच्चिरममुम् गुरुप्रोक्तम् चासौ इदमिदमभद्राय दृढमिति अपाकुर्वन् सर्वम् तव चरणभक्त्यैव ववृधे अधीतेषु श्रेष्ठम् किमिति परिपृष्टेऽथ तनये भवद्भक्तिम् वर्याम् अभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे सशूलैराविद्धः सुबहुमथितो दिग्गजगणैः महासर्पैर्दृष्टोऽप्यनशन गराहारविधुतः गिरीन्द्रावक्षिप्तोऽप्यहः परमात्मन्नयि विभो त्वयि न्यस्तात्मत्वात् किमपि न निपीडाम् अभजत् ततः शङ्काविष्टः स पुनरतिदृष्टोऽस्य जनको गुरुक्त्या तद्गेः किल वरुणपाशैस्तमरुणत् गुरोश्च सान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वम् परममपि विज्ञानमशिषत् पिता शृण्वन् बालप्रकरमखिलम् त्वत्स्तुतिपरम् रुषान्धः प्राहैनम् कुलहतकस्ते बलमिति बलम् मे वैकुण्ठः तव च जगताम् चापि सबलम् स एव त्रैलोक्यम् सकलमिति धीरोऽयमगदीत् अरे क्वासौ सकलजगदात्मा हरिरिति प्रभिन्ते स्म स्तम्भम् चलितकरवालोदितिसुतः अतः पश्चाद्विष्णो न हि वदितुमीशोऽस्मि सहसाः कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम्। दशकम् 25 स्तम्भे घट्टयतो हिरण्यकशिपोः कर्णौ समाचूर्णयन् आघूर्णज्जगदण्डकुण्डकुहरो घोरस्तवाभूद्रवः श्रुत्वायम् किल दैत्यराजहृदये पूर्वम् कदाप्यश्रुतम् कम्पः कश्चन सम्पपात चलितोऽप्यम्भोजभूर्विष्टरात् दैत्ये दिक्षु विसृष्टचक्षुषि महासंरम्भिणी स्तम्भतः सम्भूतम् न मृगात्मकम् न मनुजाकारम् वपुस्ते विभो किं भीषणमेतदद्भुतमिति व्युद्भ्रान्तचित्ते सुरे विस्फूर्जद्धवलोग्ररोमविकसद्वर्ष्मा समाजृम्भताः तप्तस्वर्णसवर्णघोर्नदतिरूक्षाक्षम् सटाकेसरप्रोत्कम्पप्रनिकुम्बिताम्बरमहो जीयात्तवेदम् वपुः व्याप्तव्याप्तमहादरी सखमुखम् खड्गोग्रवल्गन्महाजिह्वा निर्गमदृश्यमान सुमहादंष्ट्रायुगोड्डामरम् उत्सर्पद्वलिभङ्गभीषणहनुम् ह्रस्वस्थवीयस्तरग्रीवम्
पीवरदोषतोद्गतनख क्रूरांशुदूरोल्बणम् व्योमोल्लङ्घिघनाघनोपमघनप्रध्वान निर्धावितस्पर्धालुप्रकरम् नमामि भवतः तन्नारसिंहम् वपुः। नूनम् विष्णुरयम् निहन्म्यमुमिति भ्राम्यद्गदाभीषणम् दैत्येन्द्रम् समुपाद्रवन्तमधृताः दोर्भ्याम् पृथुभ्याममुम्। वीरो निर्गलितोत्थ खड्गफलके गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवनग्रासोद्यतम् त्वामहो। भ्राम्यन्तम् दितिजाधमम् पुनरपि प्रोद्गृह्य दोर्भ्याम् जवात् द्वारेथोरुयुगे निपात्य नखरान् व्युत्खाय वक्षो भुवि। निर्भिन्दन्नधिगर्भनिर्भरगलद्रक्ताम्बुबद्धोत्सवम् पायम् पायमुदैरयो बहुजगत्संहारि सिंहारवान्। त्यक्त्वा तम् हतमाशुरक्तलहरी सिक्तोन्नमद्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटलीम् चाखाद्यमाने त्वयि। भ्राम्यद्भूमिविकम्पिताम्बुधिकुलम् व्यालोलशैलोत्करम् प्रोत्सर्पत्खचरम् चराचरमहो दुःस्थामवस्थाम् दधौ। तावन्मांसवपाकरालवपुषम् घोरान्त्रमालाधरम् त्वाम् मध्ये सभमिद्धरोषमुषितम् दुर्वारगुर्वारवम्। अभ्येतुम् न शशाक कोऽपि भुवने दूरे स्थिताभीरवः सर्वे शर्वविरिञ्जवासवमुखाः प्रत्येकमस्तोषत। भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयोर्नमत्यपभये कारुण्यभाराकुलः। शान्तस्त्वम् करमस्य मूर्ध्नि समधाः स्तोत्रैरथोद्गायतः तस्या कामधियोऽपि ते निथवरम् लोकाय चानुग्रहम्। एवम् नाटितरौद्रचेष्टितविभो श्रीतापनीयाभिधः श्रुत्यन्तस्फुटगीत सर्वमहिमन् अत्यन्तशुद्धाकृते। तत्तादृङ्निखिलोत्तरम् पुनरहो कस्त्वाम् परो लङ्घयेत् प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम्। प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम्। प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम्। दशकम् 26। इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजः त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायाम् मग्नधीरालुलोके नैवागस्त्यम् प्राप्तमातिथ्यकामम्।
कुम्भोद्भूतिः सम्भृतक्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति शप्त्वाथैनं प्रत्यगात् सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यम् दुग्धाम्भोधेर्मध्यभाजित्रिकूटे क्रीडन् शैले यूथपोऽयं वशाभिः सर्वान् जन्तूनत्यवर्तिष्टशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः स्वेन स्थेम्ना दिव्यदेशत्वशक्त्या सोऽयं खेदान्न प्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः सरस्याम् यूथैः सार्धं त्वत्प्रणुन्नोऽभिरेमे हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोषि स्वकानाम् त्वत्सेवाया वैभवाद्दुर्निरोधम् युध्यन्तं तं वत्सराणां सहस्रम् प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नक्राक्रान्तं हस्तिवर्यं व्यधास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन्निर्विशेषात्मनिष्ठम् स्तोत्रं श्रेष्ठं सोऽन्वगादीत्परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैर्नाहमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् तार्क्ष्यारूढः प्रेक्षितो भूः पुरस्तात् हस्तीन्द्रं तं हस्तपद्मेन धृत्वा चक्रेण त्वं नक्रवर्यं व्यदारीः गन्धर्वेऽस्मिन्मुक्तशापे सहस्ती त्वत्सारूप्यं प्राप्य देदीप्यते स्म एतद्वृत्तं त्वां च मां च प्रगेयो गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं तेन सार्धं गतस्त्वं धिष्ण्यं विष्णो पाहि वातालयेश। दशकं 27 दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रम् काक्षान्तिस्त्वदितरदेवतांशजानाम् शापेन प्रथितजरेऽथ निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाद्याः कमलजमेत्य सर्वदेवाः निर्वाणप्रभवसमं भवन्तमापुः ब्रह्माद्यैस्तुतमहिमा चिरं तदानीं प्रादुष्टन् वरदपुरः परेण धाम्ना हे देवादितिजकुलैर्विधाय सन्धिं पीयूषं परिमथतेति पर्यशास्त्वम् सन्धानं कृतवति दानवैः सुरौघे मन्थानं नयति मदेन मन्दराद्रिम् भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वं विनिहितवान् पयः पयोधौ आधाय द्रुतमथ वासुकिं वरत्रां पाथोधौ विनिहित सर्वबीजजाले प्रारब्धे मथनविधौ सुरासुरैस्तैः
व्याजात्वं भुजगमुखे करोः सुरारीन् क्षुब्धाद्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतरभारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषीः कमठतनुं कठोरपृष्ठाम् वज्रातिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्भोधे कुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथमुन्निनेथ उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेथुर्दृढमिह सम्मदेन सर्वे आविश्य द्वितयगणेऽपि सर्पराजे वैवश्यं परिशमयन्न विवृधस्तान् उद्दामभ्रमणजवोन्नमद्गिरीन्द्रन्यस्तैकस्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोदाद् उद्भ्रान्तानुनुवुरुपात्तपुष्पवर्षाः दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात्तव किल देववारिवाहाः प्रावर्षन्नमरगणान्न दैत्यसङ्घान् उद्भ्राम्यद्बहुतिमिनक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात्। दशकं 28 गरलं तरलानलं पुरस्तात् जलधेरुद्विजगालकालकूटम् अमरस्तुतिवादमोदनिघ्नो गिरिशस्तन्निपपौ भवत्प्रियार्थम् विमथत्सु सुरासुरेषु जाता सुरभिस्तामृषिशून्यधास्त्रिधामन् हयरत्नमभूदथे भरत्नम् द्युतरुश्चाप्सरसः सुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलाम् अवलोक्य यां विलोलः सकलोऽपि स्पृहयां बभूव लोकः त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यतारीत् सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्चन् अभिषेकजलानुपातिमुग्धत्वदपाङ्गैरवभूषिताङ्गवल्लीम् मणिकुण्डलपीतचेलहारप्रमुखैस्ताममरादयोन्वभूषन् वरणस्त्रजमात्तभृङ्गनादाम् दधती सा कुचकुम्भमन्दयाना पदशिञ्चितमञ्जुनूपुरा त्वाम् कलितव्रीलविलासमाससाद गिरिशद्रुहिणादिसर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला उरसा तरसा ममानिथैनाम् भुवनानां जननीम् अनन्यभावाम् त्वदुरो विलसत्तदीक्षणश्री परिवृष्ट्या परिपुष्टमास विश्वम्
अतिमोहनविभ्रमा तदानीं मदयन्ती खलु वारुणी निरागात् तमसः पदवीमदात्वमेनाम् अतिसम्माननया महासुरेभ्यः तरुणाम्बुदसुन्दरस्तदा त्वम् ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतम् कलशे वहन् कराभ्याम् अखिलार्तिम् हरमारुतालयेश। दशकम् 29। उद्गच्छतस्तव करादमृतम् हरत्सु दैत्येषु तान शरणाननुनीय देवान् सद्यस्तिरोदधित देवभवत्प्रभावाद् उद्यत्स्वयोध्यकलहादितिजा बभूवुः श्यामामृचापि वयसापि तनुम् तदानीम् प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुराम् त्वम् पीयूषकुम्भकलहम् परिमुच्य सर्वे तृष्णाकुलाः प्रतिययुस्त्वदुरोजकुम्भे का त्वम् मृगाक्षि विभजस्व सुधामिमामित्यारूढ रागविवशान् अभियाचतोमून् विश्वस्यते मयि कथम् कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसितानतानीः मोदात् सुधाकलशमेषु ददत्सु सा त्वम् दुश्चेष्टितम् मम सहध्वमिति ब्रुवाणा पङ्क्तिप्रभेदविनिवेशितदेव दैत्या लीलाविलासगतिभिः समदाः सुधाम् ताम् अस्मास्वियम् प्रणयिनीत्यसुरेषु तेषु जोषम् स्थितेष्वथ समाप्य सुधाम् सुरेषु त्वम् भक्तलोकवशगो निजरूपमेत्य स्वर्भानुमर्धपरिपीतसुधम् व्यलावीः त्वत्तः सुधाहरणयोग्यफलम् परेषु दत्त्वा गते त्वयि सुरैः खलु ते व्यगृह्णन् घोरेऽथ मूर्च्छतिरणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहाविरासीः त्वम् कालनेमिमथमालिमुखाम् जघन्तशक्रो जघान बलिजम्भवलान् सपाकान् शुष्कार्द्रदुष्करवधे नमुचौचलूने फेनेन नारदगिरान्यरुणोरणम् त्वम् योषावपुर्दनुजमोहनमाहितम् ते श्रुत्वा विलोकन कुतूहलवान् महेशः भूतैः समम् गिरिजया च गतः पदम् ते स्तुत्वा ब्रवीद् अभिमतम् त्वमथोतिरोधाः आरामसीमनि च कन्दुकघातलीलालोलायमाननयनाम् कमनीम् मनोज्ञाम् त्वामेष वीक्ष्य विगलद्वसनाम् मनोभूवेगादनङ्गरिपुरङ्गसमालिलिङ्ग भूयोऽपि विद्रुतवतीमुपधाव्य देवो वीर्यप्रमोक्षविकसत्परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै तत्तादृशस्त्वमववात निकेतनाथ। दशकम् 30। शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुः क्रतुवर्धितोष्मा विक्रान्तिमान् भयनिलीनसुराम् त्रिलोकीम्
चक्रे वशे स तव चक्रमुखादभीतः पुत्रार्तिदर्शनवशाद् अदितिर्विषण्णा तं काश्यपं निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि पयोव्रताख्यं सा द्वादशाहमचरत् त्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुजवपुः स्वयमाविरासीः नम्रां च तामिह भवत्तनयो भवेयम् गोप्यं मदीक्षणमिति प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निदधत्तदानीं प्राप्तोऽसि गर्भमदितेः प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपम् सा द्वादशी श्रवणपुण्यदिने भवन्तम् पुण्याश्रमं तमभिवर्षति पुष्पवर्षैः हर्षाकुले सुरगणे कृततूर्यघोषे बद्ध्वाञ्जलिं जय जयेति नुतः पितृभ्याम् त्वं तत्क्षणे पटुतमं वटुरूपमाधाः तावत् प्रजापतिमुखैरुपनीयमौञ्जीदण्डाजिनाक्षवलयादिभिरर्च्यमानः देदीप्यमानवपुरीशकृताग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधम् गात्रेण भाविमहिमोचितगौरवं प्राग् व्यावृण्वतेव धरणीं चलयन्नयासीः छत्रं परोष्मतिरणार्थमिवादधानः दण्डं च दानवजनेष्विव सन्निधातुम् तां नर्मदोत्तरतटे हयमेधशालाम् आसेदुषि त्वयि रुचा तव रुद्धनेत्रैः भास्वान् किमीशदहनोऽनुसनत्कुमारः योगीनुकोऽयमिति शुक्रमुखैः शशङ्के आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिनिज्य पादौ तत्तोऽयमन्वधृतमूर्धनि तीर्थतीर्थम् प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वासतोऽनु तदिदं दितिजोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यम् सत्वं विभो गुरुपुरालय पालयेथाः।